ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षण्णवतितमं दशकं भगवद्विभूतिवर्णनम्। त्वं हि ब्रह्मैव साक्षात् परमुरुमहिमन्नक्षराणामकारः। तारो मन्त्रेषु राज्ञामनुरसि मुनिषु त्वं भृगुर्नारदोऽपि। प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयो नागानां मत्स्यनन्तः। सुरसरिदपि च स्रोतसां विश्वमूर्ते। ब्रह्मण्यानां बलिस्त्वं क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थो। भक्तानां उद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं। नास्त्यन्तस्त्वद्विभूतेर्विकसदतिशयं वस्तु सर्वं त्वमेव। त्वं जीवस्त्वं प्रदानै यदिह भवदृते तन्न किञ्चित् प्रपञ्चे। धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विकसति शतकैः सन्त्यजन्तो लभन्ते। सत्तास्फूर्तिप्रियत्वात्मकमखिल पदार्थेषु भिन्नेष्वभिन्नं। निर्मूलं विश्वमूलं परममहमिते त्वद्विबोधौ विशुद्धं। ज्ञानं कर्मापि भक्तिस्त्रितयमिह भवत् प्रापकं। तत्र तावत् निर्विण्णानामशेष विषयैः भवेत् ज्ञानयोगेऽधिकारः। सक्तानां कर्मयोगस्त्वयि विनिहितो ये तु नात्यन्तसक्ताः। नाप्यत्यन्तौ विरक्तास्त्वयि च धृतरसा भक्तियोगो ह्यमीषाम्। ज्ञानं त्वद्भक्ततां वा लघुसुकृतवशान् मर्त्यलोके लभन्ते। तस्मात् तत्रैव जन्म स्पृहयति भगवन्नागगो नारको वा। आविष्टं मान्तु दैवात् भवजलननिधि पोतायिते मत्यदेहे। त्वं कृत्वा कर्णधारं गुरुमनुगुणवार्तायितस्तारयेथाः। अव्यक्तं मार्गयन्तः श्रुतिभिरपि नयै केवलज्ञानलुब्धाः। क्लिश्यन्तेऽतीव सिद्धिं बहुतरजनुषाम् अन्त एवाप्नुवन्ति। दूरस्थः कर्मयोगेऽपि च परमफले नन्वयं भक्तियोगस्त्वामूलादेव हृद्यस्त्वरितमयि भगवन् प्रापको वर्धतां मे। ज्ञानायैवातियन्तं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन्। गाढं त्वत्पादभक्तिं शरणमयति यस्तस्य मुक्तिः कराग्रे। त्वद्ध्याने पोहतुल्या पुनरसुकरता चित्तचाञ्चल्यहेतोः। अभ्यासादाशु शक्यं तदपि वशयितुं त्वत्कृपा चारुताभ्याम्।
निर्विण्णः कर्ममार्गे खलु विषमतमे त्वत्कथादौ च गाढम् जातश्रद्धोऽपि कामानयि भुवनपते नैव शक्नोमि हातुं तद्भूयो निश्चयेन त्वयि निहितमना दोषबुद्ध्या भजस्तान् पुष्णीयां भक्तिमेव त्वयि हृदयगते मंशु नङ्क्ष्यन्ति सङ्घाः कश्चित् क्लेशार्जितार्थक्षयविमलमतिर्नुद्यमानो जनौघैः प्रागेवं प्राह विप्रो न खलु मम जनः कालकर्मग्रहा वा चेतो मे दुःखहेतुस्तदिह गुणगणं भावयत्सर्वकारीत्युक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशीं चित्तशान्तिम् ऐलः प्रागुर्वशीं प्रत्यतिविवशमनः सेवमानश्चिरन्ताम् गाढं निर्विद्य भूयो युवतिसुखमिदं क्षुद्रमेवेति गायन् त्वद्भक्तिं प्राप्य पूर्णः सुखतरमचरत् तत्त्वदुद्धूय सङ्गं भक्तो तं संक्रियामां पवनपुरपते हन्त मे रुन्धिरोगान् इति श्रीमन्नारायणीये भगवद्विभूतिवर्णनन्नाम षण्णवतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।